तृतीय स्कंदः अथ अष्टमोऽध्यायः 8th chapter from श्लोका 21 ततो निवृत्तो प्रतिलब्धकामः यमासाद्य पुनः स देवः श्वास निवृत्त चित्तः गदारूढ समाधि योगः सोजः पुरुषायुषा विप्रवृत्त योगेन विरूढ बोधः तदन्तर्हृदयेव वातम् पश्यत यन्न पूर्वम् गौरायत शेषभोग पर्यङ्क एकं पुरुषं शयानम् पत्रायुत मूर्धरत्नद्युबिर्हति हतध्वान्त युगान्ततो ये क्षिपन्तं हरितोपलाद्रेः ब्रनीवोरुरुक्ममूर्ध्नः दधारौषधि सौमनस्य वनस्रजो वेणुभुजङ्घ्रिपाङ्घ्रेः मतो विस्तरत स्वमानदेहेन लोकत्रय संग्रहेण दिव्याभरणां शुकानां व्यापासित वेशदेहम्
स्वकामाय विविक्तमार्गैः अभ्यर्चतां कामनुघङ्घ्रिपद्मम् अभ्यर्चतां कामनुघङ्घ्रिपद्मम् चिन्तयन्तं कृपया नखेन्दुमयूखभिन्नाडगुड गुलिचारुपत्रम् लोकार्तिहरस्मितेन कुण्डलमण्डितेन बिम्बभासा प्रत्यर्हयन्तं सुनसेन सुब्रुवा किञ्जल्कपिशङ्गवाससा मेखलया नितम्बे जानन्तधनेन वत्स वक्षस्थलवल्लभेन केयूरमणिप्रवेकपर्यस्तदोर्दण्डसहस्रशाखम् अव्यक्तमूलं भुवनाङ्घ्रिभेन्द्र भोगैरधिवीतवल्शम् चरौको भगवन्महीन्द्रबन्धुं सलिलोपगूढम् सहस्रहिरण्यशृङ्गम् मादुर्भवत् कौस्तुभरत्नगर्भम् माम्नाय मधुव्रतश्रिया
हरिम् वायुवग्न्यगमं त्रिधामभिः परिक्रमत्प्रादनिकैर्दुरासदम् वायु अग्नि अगमं त्रिधामभिः अगमं त्रिधामभिः वायुवग्निगमं त्रिधामभिः परिक्रमत्प्रादनिकैर्दुरासदम् हरिहेव तन्नाभिसरसरोजम् आत्मानमम्बश्वसनं वियच्छ देवो जगतो विधाता नातः परं लोक विसर्ग दृष्टिः बीजं रजसोपरक्तः प्रजासिशिक्षन् यदेव दृष्ट्वा विसर्गाभिमुखस्तमीड्यम् अव्यक्तवत्मनि अभिवेशितात्मा